भ्यो नमः हरि ओ हे स्वामीनाथ कूणाकर दीन बंधो श्री पार्वतीश मुखपंकज पद बंधो श्रीशातिदेवगणपूजित पाद वल्ली सनाथ मम देहि करावलब देवादिदेवनुत देवगणाधिनाथ देवा देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्ली सनाथ मम देहि करावलम्बम् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागमप्रणववाच्य निजस्वरूप वल्ली सनाथ मम देहि करावलम्बम् क्रौञ्चा सुरेन्द्र परिखण्डनशक्तिशूल पाशादिशस्त्रपरिमण्डित दिव्यपाणि श्रीकुण्डलीशधृततुण्डशिखेन्द्रवाह वल्ली सनाथ मम देहि करावलम्बम् देवादिदेवरथमण्डलमध्यवेद्य देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य सुरकोटिभिरीड्यमान वल्ली मम देहि करावलम्बम् हारादिरत्नमणियुक्तकिरीटहार केयूरकुण्डललसत्कवचाभिराम हे वीरतारकजयान्मरबृन्दवन्द्य वल्ली मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोहि पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरा सनाथ वल्ली सनाथ मम देहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या चित्तम् भक्त्या त्वमामवकलाधरकान्तिकान्त्या वल्ली सनाथमम देहि करावलम्बम् सुब्रह्मण्यकरावलम्बं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातरुद्धाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति